रुचं वदिष्यामि सत्यं वदिष्यामि षण्णोमवतु तद्वक्तारमवतु अवतु मा अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रश्च वरुणः शन्नो भवत्यरिगमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुक्रमः नमो ब्रह्मणे नमस्ते वायो वा त्वमेव प्रत्यक्षं ब्रह्मवादिशं जमवादिशं सत्यमवादिशं तन्नो मावीद् तद्भक्तारमावीद् आवीन् माम् आवीद्वक्तारम् ॐ शान्तिः नमो वाचे याचादिता याचानुदिताचस्मि वाचे नमो नमो वाचे नमो वाचस्पदये न मरिचिभ्यो मन्दप्रदेभ्यो मन्दप्रदभ्यो मामार्षय मन्त्रकृत मन्त्रपदयः परा धर्मां वैश्वदेवीं मन्त्रकृतो मन्त्रपदयः परा मां वाचमुद्यासकुम् शिवा मदस्ताञ्जुष्टान्दे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुपदिष्यामि मधुपतिं देवेभ्य वाचमुद्यासकुं शुश्रूषेण्यां मनुष्ये देवा प्रस्थम्मादेवावन्तशोभायै धरोनुमदन्तो ॐ शान्ति शान्ति शान्तिः सहणावदू सहणौ भुनक्तु सह वीर्यङ्करपापकैः तेजस्विनापदीतमस्तु मां विद्विषावहैः ॐ शान्तिश्शान्तिश्शान्तिः रच्चो नावृणीमहे गातुं यज्ञाय यद्भूतं यश्च भव्यम् उदामृतत्वत्येषाणः स्य विश्वा भूतानि कृपादस्यामृतं दिवि कृपादोर्द्वुदैः पुरुषः पादो सेवा भवात्पुनः अतो विश्वं व्यक्रामत् शासनानसने अभि तस्माद् विराडजायता विराजोऽतिपूरुषः पुरुषं जातमग्रतः यणदेवायजन्ता साध्यार्षयश्च ये तस्मात्ज्ञास्सर्वभुतः संवृतं वृषदाज्यं पशोगश्चागश्चक्रे वायव्याणे

का ओरुजिरेदस्मादेवान्तम् आदित्यवर्णं दमतस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा विवदन् यदास्ते यादा पुरस्ताद्य उदादहारा चक्रप्रद्धान् प्रदितस्तदस्रः मेवं विद्वाहे यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्हनाकं मयि मानः सचन्ते यत्र पूर्वे साध्यास्सन्ति देवाः अभ्यः सम्भोधपृथिव्यैरसायनाय प्रजापतिश्चरतिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां प्रथमिच्छन्ति वेदसः दे यो देवेभ्यो आतपदे यो देवानां पुरोहितः पूर्व यो देवेभ्यो जातः नमो रुचाय ब्राह्मय भुजं ब्राह्मं जनयन्तः देवा अग्रे तत ब्रुवन् यस्तैवं रार्श्वे नक्षत्राणि रूप अश्विनौ व्याक्तम् इष्टं मणिषाणा अमो मणिषाणा सर्वं मणिषाणा सहस्रशीर्षं देवं विश्वाक्तं विश्वशम्भुवम् विश्वन्नारायणं देवं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं तत्वन्नारायणपरः यश्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्भगिस्तदत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकुं समुद्रेतं विश्वशम्भुवं पद्मघोषप्रतीकाशं हृदयं साप्यतो प्रतोमुखम् अतो निट्टापि चक्रान्दिनाभ्यामुपरि तिष्ठति कालमालाकुलं वापि विश्वस्थाय गणं मगत् सदा विश्वदं बध्या गोदसन्निपं तस्यान्ते रचकं शोद्धं तस्मिन् सर्वं प्रतिष्ठितम् ीयात्मा व्यवस्थितः नीलतायतमध्यस्ता विद्युल्लेखे बभाश्वरा नीवारसूदमत्तन्वी गीता वा स्यादणोपमा तस्याविक्रमणेषु दीक्षयन्ति भुवनानि परो मात्रया धनुतान्नामादे त्वमन्वश्नुवन्ति

कुजरागिरिट्टाः कस्यो रचिक्षयन्ति भुवनानि विश्वात्संत्से भगजादभेदो लक्ष्मिपणगामिनी यस्यां गिरण्यं विन्देयं गामस्वं बुरुषा नः अश्वपूर्वार्धमध्याश्विनादप्रमोदिनी श्रियं देवीमुपक्वये श्रि प्या देवी जुषदा पां चोस्तितां निरण्यप्राकारामार्द्रां दृणन्तीं दृप्तां दर्पयन्ति पद्मे स्थितां पद्मवर्णां त्वामिगोपक्वये श्रियम् स्वामिगो भक्वये श्रीयम् पणसक्का मगो दिम्वाच सत्यम श्रीमहे पशोणा श्री सूर्यताम्यसह कर्तमेण प्रजाभूदामय संभव गद्धापा वासयमे गुले मादरम पद्ममालिनी आपत्सुदंत सुग्धाणि चिक्लेष पजमे जादेवी मातर घस्यम वास्यमेकुले आर्द्रम करने मट्टम बंगालाम पत्म मालिने संद्रम यरण्यम लक्ष्मीम जादवेदो महाबाह आर्द्रम करने मट्टम geez... सुवर्णाम क्षेमा मालिनी सबद्र गोविंदना मसंगीतनम இன்றைய தினம் ராம கோத்ஸ புண்ணிய காலத்தில் நான்காவது தினத்தில் சந்தன காப்பு அலங்காரத்தில் ராமச்சந்திர ராமச்சந்திரமூர்த்தியும் உங்களுக்கருள் பார்த்து கொண்டிருக்கிறார் மாடி மணிமாமா அபிஷேக வைங்கரியம் ஏற்று சிறப்பு வர வண்ண சிறப்பு வண்ணம் செய்து முடித்தார் எல்லோரும் ஆர்த்தி எடுத்துக்கோங்க மிக மூல மூலபாரங்கள் கொண்டிருக்கிறது சேவார்த்திகள்